सुंदरकांडे सप्तपञ्चाशत्सर्गः। ओं श्री सीतारामचंद्र परब्रह्मणे नमः। ओं नमो हनुमते नमः। अथ सुंदरकांडे अष्टपञ्चाशत्सर्गः। ओं ततस्तस्य गिरे शृंगे महेन्द्रस्य महाबलाः हनुमत्प्रमुखाः प्रीतिं हरयो जग्मुरुत्तमाम्। तन्ततः प्रीति संहृष्टः प्रीतिमन्तं महाकविं जाम्बवान् कार्यवृत्तान्तमपृच्छदनिलात्मजम्। कथं दृष्टा त्वया देवी कथं वा तत्र वर्तते तस्यां वास कथं वृत्तः क्रूरकर्मा दशाननः तत्त्वतः सर्ववेतन्नः प्रब्रूहि त्वं महाकवे। सम्मार्गिता कथं देवी किञ्च सा प्रत्यभाषत श्रुतार्थाश्चिन्तयिष्यामो भूयः कार्यविनिश्चयम्। यष्टार्थस्तत्र वक्तव्यो गतैरस्माभिरात्मवान् रक्षितव्यं च यत्तत्र तद्भवान् व्याकरोतु नः। सनियुक्तस्ततस्तेन सम्प्रहृष्टतनूरुहः प्रणम्य शिरसा देव्यै सीतायै प्रत्यभाषत। प्रत्यक्षमेव भवतां महेन्द्राग्रात् क्षमाप्लुतः उदधेर्दक्षिणं सारं काङ्क्षमाणः समाहितः। गच्छतश्च हि मे घोरं विघ्नरूपमिवाभवत् काञ्चनं शिखरं दिव्यं पश्यामि सुमनोहरं स्थितं पन्थानमावृत्य मेने विघ्नं च तन्नगम् उपसङ्गम्य तं दिव्यं काञ्चनं नगसत्तमम्। कृता मे मनसा बुद्धिर्भेत्तव्योऽयं मयेति च प्रादञ्जमया तस्य लाङ्गूलेन महागिरेः शिखरं सूर्यसङ्काशं यशीर्यतसहस्रधा। व्यवसायं च तं बुद्ध्वा सहोवाच महागिरिः पुत्रेति मधुरां वाणीं मनः प्रह्लादयन्निव। पितृव्यं चापि मां विद्धि सखायं मातरिष्मनः मैनाकमिति विख्यातं निवसन्तं महोदधौ। पक्षवन्तः पुरा पुत्र बभूवुः पर्वतोत्तमाः छन्दतः पृथिवीं चेरुर्बाधमानाः समन्ततः। श्रुत्वा नगानां चरितं महेन्द्रः पाकशासनः चिच्छेद भगवान् पक्षान् वज्रेणैषां सहस्रशः। अहं तु मोक्षितस्तस्मात् तव पित्रा महात्मना मारुतेन तदा वत्स प्रक्षिप्तोऽस्मि महार्णवे। रामस्य च मया साह्ये वर्तितव्यमरिन्दमाम् रामो धर्मभृतां श्रेष्ठो महेन्द्र समविक्रमः। एतच्छ्रुत्वा वचस्तस्य मैनाकस्य महात्मनः कार्यमावेद्य तु गिरेरुद्यतं च मनो मम। तेन चाहमनुज्ञातो मैनाकेन महात्मना स चाप्यन्तर्हितः शैलो मानुषेण वपुष्पता शरीरेण महाशैलः शैलेन च महोदधौ उत्तमं जपमास्थाय शेषं पन्थानमास्थितः। ततोऽहं सुचिरं कालं वेगेनाभ्यगमं पथि ततः पश्याम्यहं देवीं सुरसान्नागमातरं। समुद्रमध्ये सा देवी वचनं मामभाषत मम भक्षः प्रतिष्ठस्त्वममरैर्हरिसत्तमा अतस्त्वां भक्षयिष्यामि विहितस्त्वञ्चिरस्य मे। एवमुक्तः सुरसया प्राञ्जलिः प्रणतस्थितः विवर्णवदनो भूत्वा वाक्यं चेदमुदीरयम्। रामो दाशरथिः श्रीमान् प्रविष्टो दण्डकावनम् लक्ष्मणेन सह भ्रात्रा सीतया च परन्तपः। तस्य सीता हृता भार्या रावणेन दुरात्मना तस्याः सकाशं दूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साहाय्यं विषये सति। अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रति शृणोमि ते। एवमुक्ता मया सा तु सुरसा कामरूपिणी अब्रवीणातिपतेन कश्चिदेशवरो मम। एवमुक्तः सुरसया दशयोजनमारुतः ततोऽर्धगुणविस्तारो बभूवाहं क्षणेन तु मत्प्रमाणानुरूपं च व्यादितं तु मुखं मया। तद्दृष्ट्वा व्यादितं चास्यं ह्रस्वं ह्यकवनं वपुः तस्मिन् मुहूर्ते च पुनर्बभूवाङ्गुष्ठमात्रकः। अभिपत्याशु तद्वक्त्रं निर्गतोऽहं ततः क्षणात् अब्रवीत् सुरसा देवी स्वेन रूपेण मां पुनः। अर्थसिद्धि हरिश्रेष्ठ गच्छ सौम्य यथा सुखं समानय च वैदेहीं राघवेण महात्मना। सुखी भव महाबाहो प्रीतास्मि तव वानर ततोऽहं साधु साध्वीति सर्वभूतैः प्रशंसितः। ततोऽन्तरिक्षं विपुलं प्लुतोऽहं गरुडो यथा छाया मे निगृहीता च न पश्यामि किञ्चन। सोऽहं विगतवेगस्तु दिशो दश विलोकयन् न किञ्चित् तत्र पश्यामि येन मे मधुरागतिः। ततो मे बुद्धिरुत्पन्ना किन्नाम गमने मम ईदृशो विघ्न उत्पन्नो रूपं यत्र न दृश्यते। अधो भागेन मे दृष्टिः शोचता पातिता मया ततो द्राक्षामहं भीमां राक्षसीं सलिलेशयां प्रहस्य च महानादमुक्तोऽहं भीमजातया। अवस्थितमसम्भ्रान्तमिदं वाक्यमशोभनम् क्वासिकन्ता महाकायक्षुधिकाया मयेप्सितः। भक्षः प्रीणय मे देहं चिरमाहारवर्जितं बाढमित्येव तां वाणीं प्रत्यगृह्णामहं ततः। आस्य प्रमाणादिकं तस्याः कायमुपूरयम् तस्याश्चास्यं महद्भीयं वर्धते मम भक्षणे न च मां साधु बुबुधे मम वानि कृतं कृतं। ततोऽहं विपुलं रूपं संक्षिप्य निमिषान्तरात् तस्या हृदयमादाय प्रपतामि नभस्थलम्।
सा विसृष्टभुजा भीमापपातलवणाम्भसि मया पर्वतसङ्काशानि कृतहृदया सती शृणोमि खगतानां च सिद्धानां चारणैः सह राक्षसी सिंहिका भीमा क्षिप्रं हनुमता हता तां हत्वा पुनरेवाहं कृत्यमात्यैकं स्मरन् गत्वा चाहं महाध्वानं पश्यामि नगमण्डितं दक्षिणं तीरमुदधेर्लङ्का यत्र च सा पुरी अस्तन्दिनकरे याते रक्षसां निलयं पुरं प्रविष्टोऽहमविज्ञातो रक्षोभिर्भीमविक्रमैः तत्र प्रविशतश्चापि कल्पान्तघरसन्निधा अट्टहासं विमुञ्चन्ती नारीकाप्युत्थिता पुरः निधासन्तीं ततस्तां तुज्ज्वलदग्निशिरोरुहां सव्यमुष्टिप्रहारेण पराजित्य सुभैरवा प्रदोषकाले प्रविशं भीतयाहं तयोदितः अहं लङ्कापुरी वीरनिर्जिता विक्रमेण ते यस्मात् तस्मात् विजेतासि सर्वरक्षांस्य शेषतः तत्राहं सर्वरात्रं तु विचिन्वन् जनकात्मजां रावणान्तः पुरगतो न चापश्यं सुमध्यमां ततः सीतामपश्यं रावणस्य निवेशने शोकसागरमासाद्य नपानमुपलक्षये शोचदागमया दृष्टं प्राकारेण समावृतं काञ्चनेन विकृष्टेन गृहोपवनमुत्तमं सप्राकारमवप्लत्य पश्यामि बहुपादपम् अशोकवनिका मध्ये शिंशुपादाधवो महान् तमारुह्य च पश्यामि काञ्चनं कदलीवनम् अदूरे शिंशुपावृक्षात् पश्यामि वरवैन्निनीं श्यामां कमलपत्राक्षीमुपवासकृशालनां तदेकानसंवीतानजोध्वस्तशिरोर्वहां शोकसन्तापदीनाङ्गीं सीतां भर्तृहिते स्थिताम् राक्षसीभिर्विरूपाभिः क्रूराभिरभिसंवृताम् मांसशोणितभक्षाभिर्व्याघ्रीभिर्हरिणीमिव सामया राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः एकवेणीधरादीना भर्तृचिन्तापरायणा भूमिशय्या वर्णाङ्गी पद्मिनीव हिमागमे रावणाद्विनिवृत्तार्थामर्तव्यकृतनिश्चया कथञ्चिन्मृगशापाक्षी तूर्णमासादिता मया तान् दृष्ट्वा तादृशीं नारीं रामपत्नीं यशस्विनीं तत्रैव शिंशुपावृक्षे पश्यन्नहमवस्थितः ततो हलहला शब्दं काञ्चीनूपुरमिश्रितं शृणोम्यधिकगम्भीरं रावणस्य निवेशने ततोऽहं परमोद्विग्नः स्वं रूपं प्रतिसंहरन् अहं तु शिंशुपावृक्षे पक्षीवगाने स्थितः ततो रावणदाराश्च रावणश्च महाबलः तन्देशं समनुप्राप्ता यत्र सीता भवत्स्थिता तं दृष्ट्वाथ वरारोहा सीता रक्षो गणेश्वरं सङ्कुचतोरुस्तनूपीनौ बाहुभ्यां परिरभ्य च वित्रस्तां परमोद्विग्नां वीक्षमाणां ततस्ततः त्राणं किञ्चित् पश्यन्तीं वेपमानां तपस्विनीं तामुवाचत शग्रीवः सीतां परमदुःखिताम् अवाक्षिराः प्रफलितो बहुमन्यस्व मामिति यदि चेत्त्वं तु धर्माणाम् अभिनन्दसि गर्विते बहुमासावन्तरं सीते पास्यामि रुधिरं तव एतच्छ्रुत्वा वचस्तस्य रावणस्य दुरात्मनः उवाच परमक्रुद्धा सीतावचनमुत्तमम् राक्षसाधव रामस्य भार्याममिततेजसः इक्ष्वाकुकुलनाथस्य स्तुषां दशरथस्य च अवाच्यं वदतो जिह्वा कथन्न पतिता तव किं स्विद्वीर्यं तवानार्ययो मां भर्तुरसन्निधौ अपहृत्यागतः पापतेना दृष्टो महात्मना तत्त्वं रामस्य सदृशो दास्येऽप्यस्य न युज्यसे अजेयः सत्यवादी चरणश्लाघी च राघवः जानक्या परुषं वाक्यमेव मुक्तो दशाननः जज्वालसहसा कोपाच्चितास्थ इव पावकः विवृत्य नयने क्रूरे मुष्टिमुद्यम्य दक्षिणम् मैथिलीं हन्तुमारब्ध स्त्रीभिरहाः कृतं तदा स्त्रीणां मध्यात् समुत्पत्य तस्य भार्या दुरात्मनः वरामन्दोदरी नाम तया स प्रतिषेधितः उक्तश्च मधुरां वाणीं तया स मदनार्दितः सीतया तव किं कार्यं महेन्द्र समविक्रमा मया सह नमस्वार्यमद्विशिष्टा न जानकी देवगन्धर्वकन्याभिर्यक्षकन्याभिरेव च सार्धं प्रभो नमस्वेह सीतया किं करिष्यसि ततस्ताभिः समेताभिर्नारीभिः समलापलः रसाजसहसा नीतो भवनं स्वं निशाचरः याते तस्मिन् दशग्रीवे राक्षसो विकृताननाः सीता निर्भर्त्सयामासुर्वाक्यैः क्रूरैः सुदारुणैः तृणवद्भाषितं तासां गणयामास जानकी गर्जितं च तदा तासां सीतां प्राप्य निरर्थकं वृथा गर्जितनिश्चेष्टा राक्षस्यः पिशिताशलाः रावणाय शंसुस्ताः सीताध्यवसितं महत् ततस्ताः सहिताः सर्वा विहताशानिरुद्यमाः परिक्षिप्य समन्तात् ते प्रीतिस्तन्मेषं सितुमर्हसि तस्यास्तद्वचनं श्रुत्वा ह्यहमप्यब्रवं वचः देवि रामस्य भर्तुस्ते सहायो भीमविक्रमः
सुग्रीवो नाम विक्रान्तो वानरेन्द्रो महाबलः तस्य मां विद्धि भृत्यं त्वं हनुमन्तमिहागतम् भर्त्राहं प्रेषितस्तुभ्यं रामेण क्लिष्टकर्मणा इदं च पुरुषव्याघ्रः श्रीमान् दाशरथिः स्वयम् अङ्गुलीयमभिज्ञानमदात्तुभ्यं यशस्विनि तदिच्छामि त्वयाज्ञं तं देवि किं करवाण्यहम् रामलक्ष्मणयोः पार्श्वन्नयामि त्वां किमुत्तरम् एतच्छ्रुत्वा विदित्वा च सीता जनकनन्दिनी आह रावणमुत्साद्य राघवो मान्नयत्विति प्रणम्य शिरसा देवी महामार्यामनिन्दिताम् राघवस्य मनोह्लादमभिज्ञानमयाचिषम् अथ मामब्रवीत् सीता गृह्यतामयमुत्तमः मणिर्येण महाबाहू रामस्त्वां बहुमन्यते इत्युक्त्वा तु वरारोहा मणिप्रवरमद्भुतम् प्रायच्छत्परमोद्विग्ना वाचा मां सन्दिदेशः ततस्तस्यै प्रणम्याहं राजपुत्र्यै समाहितः प्रदक्षिणं परिक्राममिहाभ्युद्गतमानसः उक्तोऽहं पुनरेवेदं निश्चित्य मनसा तया हनुमान् मम वृत्तान्तं वक्तुमर्हसि राघवे यथा श्रुत्वैव निचिरात्ताबुभू रामलक्ष्मणौ सुग्रीवसहितौ वीरामुपेयातान् तथा कुरु यद्यन्यथा भवेदेतद्वौ मासौ जीवितं मम न मान् द्रक्ष्यति काकुत्स्थो म्रिये साहमनाथवत् तच्छ्रुत्वा करुणं वाक्यं क्रोधो मामभ्यवर्तत उत्तरं च मया दृष्टं कार्यशेषमनन्तरं ततो वर्धतमेकायस्तदा पर्वतसन्निभः युद्धकाङ्क्षी वनन्तच्च विनाशयितुमारभे तद्भग्नं वनषण्डन्तु भ्रान्तत्रस्तमृतग्विजम् प्रतिबुद्ध्यनिरीक्षन्ते राक्षस्यो विकृताननाः मां च दृष्ट्वा वने तस्मिन् समागम्य ततस्ततः ताः समभ्यागताः क्षिप्रं रावणाय च चक्षिरे राजन्मरमिदं दुर्गं तव भग्नं दुरात्मना वानरेण ह्यविज्ञाय तव वीर्यं महाबला दुर्बुद्धेस्तस्य राजेन्द्र तव विप्रियकारिणः वधमाज्ञापय क्षिप्रं यथासो विलयं व्रजेत् तच्छ्रुत्वा राक्षसेन्द्रेण विसृष्टा भृशदुर्जयाः राक्षसाः किङ्करा नाम रावणस्य मनोनुगाः तेषामशीतिसाहस्रं शूलमुद्गरपाणिनां मया तस्मिन् मनोद्देशे परिघेण निषोदितं तेषां तु हतशेषा ये ते कत्वा लघुविक्रमाः निहतं च महत्सैन्यं रावणाय च चक्षिरे ततो मे बुद्धिरुत्पन्ना चैत्यप्रासादमाक्रमं तत्र स्थान् राक्षसान् हत्वा शतं स्तम्भेन वै पुनः रामभूतो लङ्कायाः स वै विध्वंसितो मया ततः प्रहस्तस्य सुतं जम्बुमालिनमादिशत् राक्षसैर्बहुभिः सार्धं घोररूपैर्भयानकैः तमहं बलसम्पन्नं राक्षसं रणकोविदं परिघेणातिघोरेण सूदयामि सहानुगं तच्छ्रुत्वा राक्षसेन्द्रस्तु मन्त्रिपुत्रान् महाबलान् पदातिबलसम्पन्नान् प्रेषयामास रावणः परिघेणैव तान् सर्वान् नयामि यमसादनं मन्त्रिपुत्रान् हतान् श्रुत्वा समरे लघुविक्रमान् पञ्चसेनाग्रगान् शूरान् प्रेषयामास रावणः तानहं सह सैन्यानां सर्वान्नेवाभ्यसूदयम् ततः पुनर्दशग्रीवः पुत्रमक्षं महाबलं बहुभिराक्षसैः सार्धं प्रेषयामास रावणः तन्तु मन्दोदरी पुत्रं कुमारं रणपण्डितं सहसाखं समुत्क्रान्तं पादयोश्च गृहीतवान् चर्मासनं शतगुणं भ्रामयित्वाद्युपेशयम् तमक्षमागतं भग्नं निशम्य सदशाननः तत इन्द्रजितं नाम द्वितीयं रावणस्तुतं व्याधिदेशसुतं गृन्धो बलिनं युद्धधनुर्मदं तच्चाप्यहं बलं सर्वं तञ्च राक्षसपुङ्गमं नष्टोजसं ऋणे कृत्वा परं हर्षमुपागमं महतापि महाबाहुः प्रत्ययेन महाबलः प्रेषितो रावणेनैव समावीरैर्मुदोत्कटैः सोऽभिषक्ष्यं हि मां बुद्ध्वा स्वबलं चापमर्दितं ब्राह्मणेनास्त्रेण स तु मां प्राबध्नाच्चातिवेगितः रज्जुभिश्चाभिबध्नन्ति ततो मां तत्र राक्षसाः रावणस्य समीपं च गृहीत्वा मामुपालयन् दृष्ट्वा सम्भाषितश्चाहं रावणेन दुरात्मना पृष्टश्च लङ्कागमनं राक्षसानां च तं वधं तत्सर्वं च मया तत्र सीतार्थमिति कल्पितम् अस्याः सन्दर्शनाकाङ्क्षी प्राप्तस्त्वद्भवनं विभो मारुतस्योरसः पुत्रो वानरो हनुमानहम् रामदूतं च मां विद्धि सुग्रीव सचिवं कविं सोऽहं दूत्येन रामस्य त्वत्सकाशः शृणुतापि समादेशं यदहं प्रब्रवीमि ते राक्षसेश हरीशस्त्वां वाक्यमाह समाहितं सुग्रीवश्च महातेजाः सत्त्वां कौशलमब्रवीत् धर्मार्थकामसहितं हितं वत्स्यमुवाचः वसतो ऋष्यमूके मे पर्वते विपुलद्रुमे राघवो रमणिक्रान्तो मित्रत्वं समुपागतः तेन मे कथितं राज्ञा भार्या मे रक्षसा हृता तत्र साहाय्यमस्माकं कार्यं सर्वात्मना त्वया मया च कथितं तस्मै वालिनश्च वधं प्रति तत्र साहाय्य हेतोर्मे समयं कर्तुमर्हसि वालिना हृतराज्येन सुग्रीवेण महाप्रभुः चक्रेऽग्निसाक्षितं सख्यं राघवः सह लक्ष्मणः तेन वालिनमुत्पाट्य शरेणैकेन संयुगे वानराणां महाराज
राजः कृतः स प्लवताम् प्रभुः तस्य साहाय्यमस्माभिः कार्यम् सर्वात्मनात्म्यः तेन प्रस्थापितस्तुभ्यम् समीपमयधर्मतः क्षिप्रमानीयताम् सीतादीयताम् राघवाय च यावन्न हरयो वीराभिधमन्ति बलम् तव वानराणाम् प्रभावो हिरण्येन विदितः पुरा देवतानाम् सकाशम् च ये गच्छन्ति निमन्त्रिताः इति वानरराजस्वामाहेत्यभिहितो मया मामैक्षततः क्रुद्धश्चक्षुषा प्रदहन्निव तेन वध्योऽहमाज्ञप्तो रक्षसा रौद्रकर्मणा मत्प्रभावमविज्ञाय रावणेन दुरात्मना ततो विभीषणो नाम तस्य भ्राता महामतिः तेन राक्षसराजोऽसौ याचितो मम कारणात् नैवं राक्षसशार्दूलत्यज्यतानेष निश्चयः राजशास्त्रप्यपेतो मे मार्गः संसेव्यते त्वया दूतवध्यान दृष्टा हि राजशास्त्रेषु राक्षस दूतेन वेदितव्यं च यथार्थं हितवादिना सुमहत्यपराधेऽपि दूतस्यातुलविक्रम विरूपकरणं दृष्टं लभथोऽतीशास्त्रतः विभीषणेनैव मुक्तो रावणः सन्धिदेशतान् राक्षसानेतदेवास्य लाङ्गूलं दह्यतामिति ततस्तस्य वचश्रुत्वा मम मुच्छं समन्ततः वेष्टितं शणवल्कैश्च दीर्णैः कार्पासदैः पटैः राक्षसाः सिद्धसन्नाहास्ततस्ते चण्डविक्रमाः तदा दहन्तवे पुच्छन्निघ्नन्दः काष्ठमुष्टिभिः बद्धस्य बहुभिः पाशैर्यन्त्रितस्य राक्षसैः इमे पीडा भवत्काचिद्दिदृक्षोर्नगरलीन्दिवा ततस्ते राक्षसाः शूरा बद्धं मामग्निसंवृतम् अघोषयन् राजमार्गे नगरद्वारमागताः ततोऽहं सुमहद्रूपं संक्षिप्य पुनरात्मनः विमोचयित्वा तं बन्धं प्रकृतिस्थः स्थितः पुनः आयसं परिघङ्गृह्य तानिरक्षांस्य सूदयम् ततस्तन्नगरद्वारं वेगेनाप्लुतवानहम् पुच्छेन च प्रदीप्तेन तां पुरीं साट्टगोपुराम् दहाम्यहमसम्भ्रान्तो युगान्ताग्निरिव प्रजाः विनष्टा जानकी व्यक्तन्न ह्यदग्धः प्रदृश्यते लङ्कायां कश्चिदुद्देशः सर्वा भस्मीकृता पुरी दहता च मया लङ्का दग्धा सीता न संशयः रामस्य महत्कार्यं मयेदं विदधीकृतम् इति शोकसमाविष्टश्चिन्तयाममुपागतः अथाहं वाचमश्रौषं चारणानां शुभाक्षराम् जानकीन च दग्धेति विस्मयोदन्तभाषिताम् ततो मे बुद्धिरुत्पन्ना श्रुत्वा रामद्भुताङ्गिनम् अदग्धा जानकीत्येवं निमित्तैश्चोपलक्षिता दीप्यमाने तुलाङ्गूलेन वान्दहति पावकः हृदयं च प्रहृष्टं मे वातासुरभिगन्धिनः तैर्निमित्तैश्च दृष्टार्थैः कारणैश्च महागुणैः ऋषवाक्यैश्च सिद्धार्थैरभवं हृष्टमानसः पुनर्दृष्ट्वा च वैदेहीं विसृष्टश्च तया पुनः ततः पर्वतमासाद्य तत्रारिष्टमहं पुनः प्रतिप्लवनमारेभे युष्मद्दर्शनकाङ्क्षया ततः पवनचन्द्रार्कसिद्धगन्धर्वसेवितं पन्थानमहमाक्रम्य भवतो दृष्टवानिह राघवस्य प्रभावेण भवतां चैव तेजसा सुग्रीवस्य च कार्यार्थं मया सर्वमनुष्ठितम् एतत् सर्वं मया तत्र यथावदुपपादितं तत्र यन्न कृतं शेषं तत्सर्वं क्रियतामिति इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 58 सर्गः। ओम श्री सीतारामचंद्र परब्रह्मणे नमः। ओम नमो हनुमते नमः। अथ सुन्दरकाण्डे 59तमः सर्गः। ओम